क्लैव्यम् मास्मगमः पार्थ नैतत्त्वै उपपद्यते क्षुद्रम् हृदय दौर्बल्यम् यत्त्वोत्तिष्ठ परन्तप। హైందవీ వారి ఆధ్వర్యంలో శతశ్లోక యువగీతలోని 100 భగవద్గీత శ్లోకాలను నేర్చుకునే ప్రయత్నం చేస్తున్నాము. అందులో భాగంగా 17వ రోజు 65వ శ్లోకం నుండి 68వ శ్లోకం వరకు సాధన చేద్దాము. ఓం శ్రీకృష్ణ ब्रह्मणे नमः। ॐ श्रीकृष्ण परब्रह्मणे नमः। श्रीमद्भगवद्गीता श्रीमद्भगवद्गीता अद्वेष्टा सर्वभूतानाम् अद्वेष्टा सर्वभूतानाम् मैत्रः करण एव च मैत्रः करण एव च निर्ममो निरहंकारः निर्ममो निरहंकारः समदुःखसुखक्षमे समदुःखसुखक्षमे अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहंकारः समदुःखसुखक्षमे निर्ममो निरहंकारः समदुःखसुखक्षमे अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहंकारः समदुःखसुखक्षमे अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहंकारः समदुःखसुखक्षमे संतुष्टः सततं योगी संतुष्टः सततं योगी यतात्मा दृढनिश्चयः यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिः मय्यर्पितमनो बुद्धिः यो मद्भक्तः समे प्रियः यो मद्भक्तः समे प्रियः संतुष्टः सततं योगी यतात्मा दृढनिश्चयः संतुष्टः सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिर्यो मद्भक्तः समे प्रियः मय्यर्पितमनो बुद्धिर्यो मद्भक्तः समे प्रियः संतुष्टः सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिर्यो मद्भक्तः समे प्रियः संतुष्टः सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिर्यो मद्भक्तः समे प्रियः यस्मान्नो द्विजते लोको यस्मान्नो द्विजते लोको लोकान्नो द्विजते च यः लोकान्नो द्विजते च यः हर्षामर्षभयोद्वेगैः हर्षामर्षभयोद्वेगैः मुक्तो यः स च मे
प्रियः मुक्तो यस्य च मे प्रियः यस्मान् नो द्विजते लोको लोकान् नो द्विजते च यः यस्मान् नो द्विजते लोको लोकान् नो द्विजते च यः हर्षामर्षभयो द्वेगैर्मुक्तो यस्य च मे प्रियः हर्षामर्षभयो द्वेगैर्मुक्तो यस्य च मे प्रियः यस्मान् नो द्विजते लोको लोकान् नो द्विजते च यः हर्षामर्षभयो द्वेगैर्मुक्तो यस्य च मे प्रियः यस्मान् नो द्विजते लोको लोकान् नो द्विजते च यः हर्षामर्षभयो द्वेगैर्मुक्तो यस्य च मे प्रियः अनपेक्षक्षुचिर्दक्ष अनपेक्षशुचिर्धक्ष उदासीनो गतव्यथः उदासीनो गतव्यतः सर्वारम्भपरित्यागी सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः यो मद्भक्तः स मे प्रियः अनपेक्षशुचिर्दक्ष उदासीनो गतव्यथः अनपेक्षशुचिर्धक्ष उदासीनो गतव्यतः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः अनपेक्षशुचिर्दक्ष उदासीनो गतव्यथः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः अनपेक्षशुचिर्धक्ष उदासीनो गतव्यतः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः